घृतं निरति पिबति आयुः वै घृतम् अमृतं हिरण्यम् अमृतादौ एव आयुः निरति पिबति शतमानमिति शतमानं भवति शतायुरिति शता आयुः पुरुषः शतेन्द्रिय इति शता इन्द्रियः आयुषी एव इन्द्रिये प्रतीति तिष्ठति अथो इति खलु यावतीः समाः एष्यन् मन्येत तावन्मानमिति तावतो मानं स्यात् समृद्ध्या इति समृद्ध्यै इमम् अग्ने आयुषे वर्चसे कृधि इति आह आयुः एव अस्मिन्नो वर्चः दधाति विश्वे देवाः जरदष्टिरिति जरदो अष्टिः यथा असतो इति आह जरदष्टिमिति जरद् अष्टिम् एव एनं करोति अग्निः आयुष्मान् इति हस्तं गृह्णाति एते वै देवाः आयुष्मन्तः ते एव अस्मिन्नो आयुः दधति सर्वम् आयुः एति।